वरुणान्तरिक्षं महित्वा उपस्थे देदेव्यतिरग्निमन्नादमन्नाध्यायाद कलेन्द्राय महनीय गुणात्मजे चक्रवर्ती तनोजाय सार्वभौमाय मंगल वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहन रूपाय पुण्यश्लोकाय मंगलो मंगलाशासन परैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मंगलो शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठ रोचनो रोचमान शोभन शोभमान कल्याणः आचम्य प्राणानायम्य केशवाय नमः ॐ नारायणाय नमः रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्च गातु वेशजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारो ओम शांति शांति शांतिः भूमिर्भूम కూర్చో కింద కూర్చో భూమిర్భూం న వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం ధ్రువేణ అవిషా వరుణో ధ్రువం దేవో బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం ओम ओषधय सम्मदन्ते सोमेन सा राज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि ओम ध्रुवं ध्रुवेण अभिषा तस्मै देवा अधिब्रुवन् अयं च ब्रह्मणस्पतिः गातुं यज्ञाय गातुं यज्ञपते दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्च गातु भेषजो शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्ति शान्ति शान्तिः स्वामी पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं वृतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा नवदांजलि श्रीकांत नवदांजलि व्याक्रामदो शासना नशने अभिः तस्मात् विराड जायत विराजो अधिपुरुषः सजातो अच्चारिच्यत पश्चात् भूमि मधोपुरः यत्पुरुषेण अविशा देवा यज्ञमतन्वत वसन्तो अस्य सीदाज्ञो ओम नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः ओषधये साजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इंद्रश्चाग्निश्च राष्ट्रं धारय ओम भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थे देदेव्यरिदेग्निमन्नादमन्नाज्जायाददे आयंगौ पुष्णिरक्रमीद इट्ला मादनं पुरः पितरञ्च प्रयस्तुवः इट्ला श्री प्रत्यस्य वहज्जुभिः अस्य प्राणादपानश्चन्तश्चरति रोचना व्यक्षन् महिषस्वः यत्वा क्रुद्धा पर्वं यदवर्चा सुकल्पमग्ने तत्तव पुनस्तो दीपयामसि
यत्ते मन्युपरोक्तस्य पृथ्वी मधुधद्वदे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद् वसुधा देवी वासवे ब्रह्मवर्चस पितॄणां स्तोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणे देवी प्रसूवरे सदने सच्चायने सीता समुद्रवती सावित्री ख्यनो देवी मक्यंगे महोदरणे महोज्जदिष्टतो शृंगे शृंगे यज्ञे यज्ञे विभीषणे इंद्रपत्नी व्यापिनी सरसिजलिधा वायुमती जलशयने श्रियंधाराजा सच्चंदो परिमेदिने ध्रुवं देवो बृहस्पतिः चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण अविशा तस्मै देव अधिब्रुवन् अयं च ब्रह्मणस्पतिः सूर्यादीनां नवानां ग्रहाण इत्येता सुप्रसन्ना वरदा भवतु। ओम या फलनेर्या फला पुष्पाया च पुष्पने